श्रीगुरुभ्यो नमः। हरिः ओम। एकादशोऽध्यायः from shloka number 26 till the end of chapter 11, that is shloka number 55. ज्वालाकराळमत्युग्र ज्वालाकरालमत्युग्र ज्वालाकरालमत्युग्र ज्वालाकरालमत्युग्र. Actually it should be ज्वालाकराळमत्युग्रम. ज्वालाकरालमत्युग्रम ज्वालाकरालमत्युग्रम ज्वालाकरालमत्युग्रम. अशेषासुरसूदनम् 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 अशेषासुरसूदनम्. त्रिशूलं पातु नो भीतेर् त्रिशूलं पातु नो भीतेर् त्रिशूलं पातु नो भीतेर् त्रिशूलं पातु नो भीतेर्. भद्रकाळि नमोऽस्तु ते भद्रकाळि नमोऽस्तु ते भद्रकाळि नमोऽस्तु ते भद्रकाळि नमोऽस्तु ते. हिनस्ति दैत्यतेजांसि हिनस्ति दैत्यतेजांसि हिनस्ति दैत्यतेजांसि हिनस्ति दैत्यतेजांसि. स्वनेनापूर्यया जगत् स्वनेनापूर्यया जगत् स्वनेनापूर्यया जगत् स्वनेनापूर्यया जगत्. सा घण्टा पातु नो देवि सा घण्टा पातु नो देवि सा घण्टा पातु नो देवि सा घण्टा पातु नो देवि. पापेभ्यो नः सुतानिव पापेभ्यो नः सुतानिव पापेभ्यो नः सुतानिव पापेभ्यो नः सुतानिव. असुरासृग्वसा पङ्क असुरासृग्वसा पङ्क असुरासृग्वसा पङ्क असुरासृग्वसा पङ्क. चर्चितस्ते करोज्ज्वलः चर्चितस्ते करोज्ज्वलः चर्चितस्ते करोज्ज्वलः चर्चितस्ते करोज्ज्वलः. शुभाय खड्गो भवतु शुभाय खड्गो भवतु शुभाय खड्गो भवतु शुभाय खड्गो भवतु. चण्डिके त्वां नता वयम् चण्डिके त्वां नता वयम् चण्डिके त्वां नता वयम् चण्डिके त्वां नता वयम्. रोगानशेषानपहंसि तुष्टा रोगानशेषानपहंसि तुष्टान् रोगानशेषानपहंसि तुष्टान् रोगानशेषानपहंसि तुष्टान्. रुष्टा तु कामान् सकलानभीष्टान् रुष्टा तु कामान् सकलानभीष्टान् रुष्टा तु कामान् सकलानभीष्टान् रुष्टा तु कामान् सकलानभीष्टान्. त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितानां न विपन्नराणां त्वामाश्रितानां न विपन्नराणां. त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रिता ह्याश्रयतां प्रयान्ति. he plus hya ya will become hya. Small he plus ya will become hya. That's why tvamāśrita hyāśrayatam prayanti. It can also be said like that. So full shloka now. रोगानशेषानपहंसि तुष्टान् रुष्टातु कामान् सकलान्नभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति.
रोगानशेषानपहंसि तुष्टान् दृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति. Is it correct, Guruji? Correct. एतत्कृतं यत्कदनं त्वयाद्य एतत्कृतं यत्कदनं त्वयाद्य एतत्कृतं यत्कदनं त्वयाद्य एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां धर्मद्विषां देवि महासुराणां धर्मद्विषां देवि महासुराणां धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुदात्ममूर्तिम् रूपैरनेकैर्बहुधात्ममूर्तिं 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 कृत्वाम्बिके तत्प्रकरोति कान्या कृत्वाम्बिके तत्प्रकरोति कान्या कृत्वाम्बिके तत्प्रकरोति कान्या कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेश Guruji, do we have to do this the previous slokam, the whole slokam, or is it can okay. एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुदात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेश विद्यासु शास्त्रेषु विवेकदीपेश विद्यासु शास्त्रेषु विवेकदीपेश विद्यासु शास्त्रेषु विवेकदीपेश. The normal way it would have been Deepeshu Vadyeshu, but since we are joining, I stopped here at a logical point. Viveka Deepesh. The next line will be Vadyeshu Vakyeshu Chakatvadhanya. वाद्येषु वाक्येषु चकात्वदन्या वाद्येषु वाक्येषु चकात्वदन्या वाद्येषु वाक्येषु चकात्वदन्या ममत्वगर्तेति महान्धकारे ममत्वगर्तेति महान्धकारे ममत्वगर्तेति महान्धकारे ममत्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् विभ्रामयत्येतदतीव विश्वं विभ्रामयत्येतदतीव विश्वं विभ्रामयत्येतदतीव विश्वम्. विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या ममत्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम्. विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चकात्वदन्या ममत्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम्. रक्षांसि यत्रोग्रविशाश्च नागा रक्षांसि यत्रोग्रविशाश्च नागा रक्षांसि यत्रोग्रविशाश्च नागा रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयो दस्युबलानि यत्र यत्रारयो दस्युबलानि यत्र यत्रारयो दस्युबलानि यत्र
यत्रारयो दस्युबलानि यत्र दावानलो तत्र तथा दावानलो यत्र तथाब्धिमध्ये दावानलो यत्र तथाब्धिमध्ये दावानलो यत्र तथाब्धिमध्ये दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिभासि विश्वम् तत्र स्थिता त्वं परिपासि विश्वं तत्र स्थिता त्वं परिपासि विश्वं तत्र स्थिता त्वं परिपासि विश्वम् Do we have to do this sloka again? Yes, Guruji. Okay. रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोधस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिभासि विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वम् विश्वेश्वरी त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिका धारयसीह विश्वम् विश्वात्मिका धारयसीह विश्वं विश्वात्मिका धारयसीह विश्वं विश्वात्मिका धारयसीह विश्वम् विश्वेशवन्द्या भवती भवन्ति विश्वेशवन्द्या भवती भवन्ति विश्वेशवन्द्या भवती भवन्ति विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः विश्वाश्रयां ये त्वयि भक्तिनम्राः विश्वाश्रया ये त्वयि भक्तिनम्राः विश्वाश्रया ये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेर् देवि प्रसीद परिपालय नोरिभीतेर् देवि प्रसीद परिपालय नोरिभीतेर् देवि प्रसीद परिपालय नोरिभीतेर् नित्यं यथासुरवधादधुनैव सद्यः नित्यं यथासुरवधादधुनैव सद्यः नित्यं यथासुरवधादधुनैव सद्यः नित्यं यथासुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु पापानि सर्वजगतां प्रशमं नयाशु पापानि सर्वजगतां प्रशमं नयाशु पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् उत्पातपाकजनितांश्च महोपसर्गान् उत्पातपाकजनितांश्च महोपसर्गान् उत्पातपाकजनितांश्च महोपसर्गान् देवि प्रसीद परिपालय नोरिभीतेर्नित्यं यथासुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु उत्पातपाकजनितांश्च महोपसर्गान् देवि प्रसीद परिपालय नोरिभीतेर्नित्यं यथासुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवी विश्वार्तिहारिणी प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव त्रैलोक्यवासिनामीढ्ये लोकानां वरदा भव
त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच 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 वरदाहं सुरगणा वरदाहं सुरगणा वरं यं मनसेच्छत वरं यं मनसेच्छथ because of anuswaram it will become varam yanmanasechata yam plus ma it will become varam yanmanasechata वरं यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि त्वं वृणुध्वं प्रयच्छामि तं वृणुध्वं प्रयच्छामि तं वृणध्वं प्रयच्छामि तं वृणध्वं प्रयच्छामि तं वृणध्वं प्रयच्छामि वृणु तं वृणुध्वं प्रयच्छामि तं वृणध्वं प्रयच्छामि तं वृणध्वं त्वं वृणुध्वं प्रयच्छामि त्वं वृणुध्वं तं वृणुध्वं प्रयच्छामि गुरुजी करेक्ट तं वृणुध्वं प्रयच्छामि तं वृणुध्वं प्रयच्छामि जगताम् उपकारकं देवावूचुः देवावूचुः सर्वाबाधाप्रशमनं सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् अस्मद्वैरिविनाशनम् देव्युवाच देव्युवाच वैवस्वतेऽन्तरे प्राप्ते वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ उत्पत्स्येते महासुरौ उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी
विन्ध्याचलनिवासिनी विन्ध्याचलनिवासिनी विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण पुनरप्यति रौद्रेण पुनरप्यति रौद्रेण पुनरप्यति रौद्रेण रूपेण पृथिवीतले रूपेण पृथिवीतले रूपेण पृथिवीतले रूपेण पृथिवीतले अवतीर्य हनिष्यामि अवतीर्य हनिष्यामि अवतीर्य हनिष्यामि अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् वैप्रचित्तांश्च दानवान् वैप्रचित्तांश्च दानवान् वैप्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् भक्षयन्त्याश्च तानुग्रान् भक्षयन्त्याश्च तानुग्रान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् वैप्रचित्तान् महासुरान् वैप्रचित्तान् महासुरान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति रक्तादन्ता भविष्यन्ति रक्तादन्ता भविष्यन्ति रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः दाडिमी कुसुमोपमाः दाडिमी कुसुमोपमाः दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे ततो मां देवताः स्वर्गे ततो मां देवताः स्वर्गे ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः मर्त्यलोके च मानवाः मर्त्यलोके च मानवाः मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति स्तुवन्तो व्याहरिष्यन्ति स्तुवन्तो व्याहरिष्यन्ति स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् सततं रक्तदन्तिकाम् सततं रक्तदन्तिकाम् सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या भूयश्च शतवार्षिक्या भूयश्च शतवार्षिक्या भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मनावृष्ट्या मनम्भसि मनावृष्ट्या मनम्भसि मनावृष्ट्या मनम्भसि मुनिभिः संस्मृता भूमौ मुनिभिः संस्मृता भूमौ मुनिभिः संस्मृता भूमौ मुनिभिः संस्मृता भूमौ सम्भविष्यां ययो निजा सम्भविष्यां ययो निज सम्भविष्यां ययो निज सम्भविष्यां ययो निज ततः शतेन नेत्राणां ततः शतेन नेत्राणां ततः शतेन नेत्राणां ततः शतेन नेत्राणां निरीशिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन्. Correct. Here the ik you have to hold it with the niri. So you whatever you did was perfect. Niरीक्षिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन् निरीक्षिष्याम्यहं मुनीन्. कीर्तयिष्यन्ति मनुजाः कीर्तयिष्यन्ति मनुजाः कीर्तयिष्यन्ति मनुजाः कीर्तयिष्यन्ति मनुजाः तथाक्षीम् इति मां ततः तथाक्षीमिति मां ततः तथाक्षीमिति मां शताक्षी शताक्षीमिति मां ततः शताक्षीमिति मां ततः
शताक्षीमिति मां ततः ततोऽहमखिलं लोकम् ततोऽहमखिलं लोकं ततोऽहमखिलं लोकं ततोऽहमखिलं लोकम् आत्मदेहसमुद्भवैः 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 भरिष्यामि सुराः शाकैर् भरिष्यामि सुराः शाकैर् भरिष्यामि सुराः शाकैर् भरिष्यामि सुराः शाकैर् आवृष्टेः प्राणधारकैः आवृष्टेः प्राणधारकैः आवृष्टेः प्राणधारकैः आवृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिम् शाकम्भरीति विख्यातिं शाकम्भरीति विख्यातिं शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तदा यास्याम्यहं भुवि तदा यास्याम्यहं भुवि तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि तत्रैव च वधिष्यामि तत्रैव च वधिष्यामि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् दुर्गमाख्यं महासुरं दुर्गमाख्यं महासुरं दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातम् दुर्गादेवीति विख्यातं दुर्गादेवीति विख्यातं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति तन्मे नाम भविष्यति तन्मे नाम भविष्यति तन्मे नाम भविष्यति पुनश्चाहं यदा भीमम् पुनश्चाहं यदा भीमं पुनश्चाहं यदा भीमं पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रूपं कृत्वा हिमाचले रूपं कृत्वा हिमाचले रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि रक्षांसि भक्षयिष्यामि रक्षांसि भक्षयिष्यामि रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् मुनीनां त्राणकारणात् मुनीनां त्राणकारणात् मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे तदा मां मुनयः सर्वे तदा मां मुनयः सर्वे तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः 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 भीमादेवीति विख्यातम् भीमादेवीति विख्यातं भीमादेवीति विख्यातं भीमादेवीति विख्यातं तन्मे नाम भविष्यति तन्मे नाम भविष्यति तन्मे नाम भविष्यति तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये यदा ऋणाख्यस्त्रैलोक्ये यदा ऋणाख्यस्त्रैलोक्ये यदा ऋणाख्यस्त्रैलोक्ये महाबाधां करिष्यति महाबाधां करिष्यति महाबाधां करिष्यति महाबाधां करिष्यति तदाहं भ्रामरं रूपम् तदाहं भ्रामरं रूपं तदाहं भ्रामरं रूपं तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येयषट्पदम् कृत्वा सङ्ख्येयषट्पदं कृत्वा सङ्ख्येयषट्पदं कृत्वा सङ्ख्येयषट्पदं त्रैलोक्यस्य हितार्थाय त्रैलोक्यस्य हितार्थाय त्रैलोक्यस्य हितार्थाय त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम्
वधिष्यामि महासुरं वधिष्यामि महासुरं वधिष्यामि महासुरं भ्रामरीति च मां लोकास् भ्रामरीति च मां लोकास् भ्रामरीति च मां लोकास् भ्रामरीति च मां लोकास् तदा स्तोष्यन्ति सर्वतः तदा स्तोष्यन्ति सर्वतः तदा स्तोष्यन्ति सर्वतः तदा स्तोष्यन्ति सर्वतः. Guruji, if we read the last line together, भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः. Is that correct, Guruji? Correct. Because the sa and ta together pronunciation comes, right? Correct. Lokastada. Correct. Okay. Thank you, Guruji. Yeah. Can you do that full sentence once more? भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः. इत्थं यदा यदा बाधा इत्थं यदा यदा बाधा इत्थं यदा यदा बाधा इत्थं यदा यदा बाधा दानवोत्था भविष्यति दानवोत्था भविष्यति दानवोत्था भविष्यति दानवोत्था भविष्यति तदा तदावतीर्याहम् तदा तदावतीर्याहम् तदा तदावतीर्याहम् तदा तदावतीर्याहम् करिष्याम्यरि संक्षयम् करिष्याम्यरि संक्षयम् करिष्याम्यरि संक्षयम् करिष्याम्यरि संक्षयम्. ॐ श्री जगदम्बार्पणमस्तु. ॐ श्री जगदम्बार्पणमस्तु. ॐ श्री गुरुभ्यो नमः.